भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। बालरूपधरं स्कन्दं यया क्रीडितमङ्कगे स्नेहमयी मातरं तां प्रणमामि पुनः पुनः। दिव्यतेजसमायुक्तां सर्वलोकैकपूजितां दुःखदारिद्र्यनाशिन्ये नमो देवि स्कन्दमाते। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। भक्तवत्सलतां देवीं सर्वसिद्धिप्रदायिनीं मङ्गलामोक्षदां नित्यां वन्दे स्कन्दमातरम्। शरणागतवत्सलां देवीं सर्वरोगनिवारिणीं भवसागरदात्रीं तां प्रणमामि जगदम्बिकां। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। सिंहासनगता देवी चतुर्भुजसमन्वितां वरदाभयहस्तां तां नमामि स्कन्दमातरम्। यस्या स्मरणमात्रेण सर्वपापक्षयो भवेत् तां नमामि जगद्धात्रीं स्कन्दमातरमम्बिकां। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। नमामि स्कन्दमातरं शशिधरविभूषितां सिंहवाहनसमायुक्तां पद्मासिनां शुभप्रदां। कार्तिकेयजननी देवी त्रिनेत्रां चन्द्रशेखरां करुणार्द्रां कमलाक्षीं भक्तानाहितकारिणीं। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। शुभ्रवस्त्रपरिधाना दिव्याभरणभूषितां हस्सदृशसौम्यवर्णां लोकानुग्रहकारिणीं पद्महस्तां पद्मनेत्रां पद्मासनस्वस्थितां सर्वसौभाग्यदात्रीं तां वन्दे स्कन्दमातरम्। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। बालरूपधरं स्कन्दं यया क्रीडितमङ्कगे स्नेहमयी मातरं तां प्रणमामि पुनः पुनः। दिव्यते
शशिधर विभूषितां सिंहवाहनसमायुक्तां पद्मासिनां शुभप्रदां कार्तिकेयजननी देवी त्रिनेत्रां चन्द्रशेखरां करुणार्द्रां कमलाक्षीं भक्तानाहितकारिणीं जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे शुभ्रवस्त्रपरिधाना दिव्याभरणभूषितां हस्तदृशसौम्यवर्णां लोकानुग्रहकारिणी पद्महस्तां पद्मनेत्रां पद्मासनस्वस्थितां सर्वसौभाग्यदात्रीं तां वन्दे स्कन्दमातरं जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे बालरूपधरं स्कन्दं यया क्रीडितमङ्कगे स्नेहमयी मातरं तां प्रणमामि पुनः पुनः दिव्यतेजसमायुक्तां सर्वलोकैकपूजितां दुःखदारिद्र्यनाशिन्ये नमो देवि स्कन्दमाते जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे भक्तवत्सलतां देवीं सर्वसिद्धिप्रदायिनीं मङ्गलामोक्षदां नित्यां वन्दे स्कन्दमातरम् शरणागतवत्सलां देवीं सर्वरोगनिवारिणीं भवसागरदात्रीं तां प्रणमामि जगदम्बिकां जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे सिंहासनगता देवी चतुर्भुजसमन्वितां वरदाभयहस्तां तां नमामि स्कन्दमातरं यस्या स्मरणमात्रेण सर्वपापक्षयो भवेत् तां नमामि जगद्धात्रीं स्कन्दमातरमम्बिकां जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे नमामि स्कन्दमातरं शशिधर विभूषितां सिंहवाहनसमायुक्तां पद्मासिनां शुभप्रदां कार्तिकेयजननी देवी त्रिनेत्रां चन्द्रशेखरां करुणार्द्रां कमलाक्षीं भक्तानाहितकारिणीं जय जय हे स्कन्दमाते भक्तजनहितकारिणी
भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। बालरूपधरं स्कन्दं यया क्रीडितमङ्कगे स्नेहमयी मातरं तां प्रणमामि पुनः पुनः। दिव्यतेजसमायुक्तां सर्वलोकैकपूजितां दुःखदारिद्र्यनाशिन्ये नमो देवि स्कन्दमाते। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। भक्तवत्सलतां देवीं सर्वसिद्धिप्रदायिनीं मङ्गलामोक्षदां नित्यां वन्दे स्कन्दमातरम्। शरणागतवत्सलां देवीं सर्वरोगनिवारिणीं भवसागरदात्रीं तां प्रणमामि जगदम्बिकां। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। सिंहासनगता देवी चतुर्भुजसमन्विता वरदाभयहस्तां तां नमामि स्कन्दमातरम्। यस्या स्मरणमात्रेण सर्वपापक्षयो भवेत् तां नमामि जगद्धात्री स्कन्दमातरमम्बिकां। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। नमामि स्कन्दमातरं शशिधरविभूषितां सिंहवाहनसमायुक्तां पद्मासिनां शुभप्रदां। कार्तिकेयजननी देवी त्रिनेत्रां चन्द्रशेखरां करुणार्द्रां कमलाक्षीं भक्तानाहितकारिणीं। जय जय हे स्कन्दमाते भक्तजनहितकारिणी शुभं देहि सदा मातः सर्वमङ्गलं प्रदेहि मे। शुभ्रवस्त्रपरिधाना दिव्याभरणभूषितां हस्तदृशसौम्यवर्णां लोकानुग्रहकारिणीं पद्महस्तां पद्मनेत्रां पद्मासनस्मस्थितां सर्वसौभाग्यदात्रीं तां वन्दे स्कन्दमातरम्। जय जय हे स्कन्दमाते भक्तजनहित